श्री गोमात्रे नमः। अद्य वासरः पञ्चाङ्गम् आङ्ग्लेयसंवत्सरप्रकारेण जून् मासे गुरुवासरे 11 दिनाङ्कः 2026 वर्षे सनातनपञ्चाङ्गप्रकारेण श्रीपराभवनामसंवत्सरे उत्तरायणे ग्रीष्मऋतु अधिकज्येष्ठमासे कृष्णपक्षे बृहस्पतिवासरे एकादश्यां तिथौ रेवतीनक्षत्रम्। अद्य एकादशी नाम उपासना एकादशी। तदैव विष्णुनामस्मरणमुत्तमम्। तस्य देवस्य प्रीत्यर्थम् अहम् एकं श्लोकं पठामि। द्रव्ययज्ञस्तपोयज्ञा योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञस्य यताः संसृता व्रताः। सर्वेषामपि विष्णु अनुग्रहप्राप्तिरस्तु। शुभमस्तु। तदास्तु।